पश्य दिव्या एषः मम विद्यालय। मम विद्यालय सुन्दर अस्ति। सत्यं विद्यालय विशालः अपि अस्ति। अहं विद्यालये आगच्छति। विद्यालयस्य आरम्भः कदा भवति? मम विद्यालये आरम्भः 11:15 भवति। आरम्भे अहं प्रार्थनाखण्डं गच्छामि। तत्र अहं प्रार्थना करोमि। भवती वर्गखण्डः कुत्र अस्ति? मम वर्गखण्ड प्रार्थनाखण्ड समीपे एव अस्ति। भवत्याः वर्गशिक्षकः कः अस्ति? प्रशान्त सर मम वर्गशिक्षकः अस्ति। सः संस्कृतं पाठयति। भवती विद्यालये पुस्तकालयः अस्ति वा? आम्, अहं पुस्तकालये पुस्तकं पठामि। मम विद्यालये विशालक्रीडाङ्गणम् अपि अस्ति। विरामसमये अहं तत्र क्रीडामि। अहो, भवती विद्यालये रमणीयम् उद्यानम् अपि अस्ति। न केवल उद्याने औषधबाग अपि अस्ति। भवत्याः रोपितः वृक्षः अपि अस्ति। आम्, पश्य एषः वृक्षः मया रोपितः अस्ति। उत्तमम्, तर्हि भवान् गृहं कदा आगच्छति? अहं सायं 5:00 गृहं गच्छामि। भवती विद्यालये नन्नु सुन्दर अस्ति।